भाजश्च संघते क्षीरोदकस्नानं समर्पयामि दिक्रावृणो अगारजं जिष्णोरस्तुश्च भाजिनः सुरभिनोमुखाकरदप्रणयोगं जिदार्जदोदधिस्नानं समर्पयामि दिक्रावृणो अगारजं जिष्णोरस्तुश्च भाजिनः सुरभिनो मुखाकरदप्रणयोगं जिदार्जदोदधिस्नानं समर्पयामि दिक्रावृणो अगारजं जिष्णोरस्तुश्च भाजिनः सुरभिनो मुखाकरदप्रणयोगं जिदार्जदोदधिस्नानं समर्पयामि दिक्रावृणो अगारजं जिष्णोरस्तुश्च भाजिनः सुरभिनो मुखाकरदप्रणयोगं जिदार्जदोदधिस्नानं समर्पयामि दधिस्नानन्तरमाज्याभिषेकान् कृत्ये यावच्छिद्रेण पवित्रेण वसो सूर्यस्य रश्मिभिः आज्योदकास्नानं समर्पयामि मधुवादारुतारते मदक्षरन्ति सिन्धवः माघ्रेण सन्तोषदेः मदवक्वार्त्यवकंशदः मदज्योरस्वनः पिता वदमानो वनस्पतिर्वधुमागमस्तु सूर्यः माद्वीर्घाभो भवन्तुनः इति मधुस्नानं समर्पयामि मधुवादारुतारते मदक्षरन्ति सिन्धवः माघ्रेण सन्तोषदेः मदवक्वार्त्यवकंशदः मदज्योरस्वनः पिता वदमानो वनस्पतिर्वधुमागमस्तु सूर्यः माद्वीर्घाभो भवन्तुनः मधुस्नानं समर्पयामि मधुस्नानन्तरं मित्राभिषेकान् च करिष्ये दातुरिन्द्रारथवीन्द्राम्ये दातुर्मित्रारवरुणारभारवे बृहस्पते बुधवामदाब्जः चक्रोदकस्नानं समर्पयामि या परनिर्या आबला पुष्पाराश्राप्सुरेः बृहस्पतिप्रसूता स्थानो मुञ्चन्तुं हातः फलोधका स्नानं समर्पयामि या परनिर्बला पुष्पाराश्राप्सुरेः बृहस्पतिप्रसूता स्थानो मुञ्चन्तुं हातः कदलीफल काश्मीरफलस्नानं समर्पयामि या प्रणीर्या आबला पुष्पाराश्राप्सुरेः बृहस्पतिप्रसूता स्थानो मुञ्चन्तुं हातः फलोदकस्नानं समर्पयामि या प्रणीर्या आबला पुष्पाराश्राप्सुरेः बृहस्पतिप्रसूता स्थानो मुञ्चन्तुं हातः कदलीफलस्नानं समर्पयामि या प्रणीर्या आबला पुष्पाराश्राप्सुरेः बृहस्पतिप्रसूता स्थानो मुञ्चन्तुं हातः फलोदकस्नानं समर्पयामि फलस्नानन्तरं दुर्गा परमेश्वरी मातृदेवतायै नमो नमः यथाशक्तिधूपमाग्रापयामि वनस्पतिर्भवो दिव्यो गन्धाढ्यो गन्धमुत्तमः आग्रेयस्सर्वदेवानां धूपोरं प्रतिगुह्यतां धूपमाग्रापयामि साध्यं त्रिवणियुक्तमण्डिना लोलितं मया ग्रहाणमङ्गलं दीपं त्रैलोक्यदिविराभः भक्त्यादिपं प्रेक्षामि देवार परमात्मने नमः धूपमाग्रापयामि वनस्पतिर्भवो दिव्यो गन्धाढ्यो गन्धमुत्तमहाग्रेयस्सर्वदेवानां धूपोरं प्रतिगुह्यतां धूपमाग्रापयामि धूपानन्तरं स्थापिता प्रत्यक्षदीपं दर्शयामि धूपानन्तरं यथाशक्तिनारीकेलफला अभिषेकान् कृष्येयापनैरफला पुष्पाराश्राप्सुरेः बृहस्पतिप्रसूता स्थानो मुञ्चन्तुं हातः नारीकेलफला स्नानं समर्पयामि यापनैरफला पुष्पाराश्राप्सुरेः बृहस्पतिप्रसूता स्थानो मुञ्चन्तुं हातः फलोधका स्नानं समर्पयामि याप्रणीर्या आबला पुष्पाराश्राप्सुरेः बृहस्पतिप्रसूता स्थानो मुञ्चन्तुं हातः नारीकेलफला स्नानं समर्पयामि परस्नानन्तरं पिताशक्तिनीराजनं ॐ लङ्कायां शङ्करी देवी कामाक्षी गञ्जिकाफले वृद्धिं नेत्रङ्कला देवी चामुण्डे क्रौञ्चपट्टने अल्लम्बूरे जोगुलाम्ब श्रीशैले प्रवराम्बिका कोल्लापुरे महालक्ष्मी महार्ये एकवीरिका उज्जैन्या महङ्कारे पीतिकारा पुरोहोतिका वड्यान्याङ्गिरिजा देवी मानिक्यां दक्षमट्टिहरिक्षेत्रे कामरूपी प्रयागे माधवेश्वरेश्वरा रामेश्वरी देवी गदा माङ्गल्यकोटिका मादान्यां शालाक्षी काश्मीरे सरस्वती अष्टादशानि पीठानि योगिनाभिदुर्लभं सायङ्कालवेत्तं सर्वचित्रणाशनं सर्वरोगहरं दिव्यं सर्वसंस्कारकं शुभं श्रीमात्रे नमोर्वः शम्भवे नमः नमस्ते भगवन् विश्वेश्वराय महादेवाय त्रिपुरान्तकार त्रिकाग्निकाराय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः नीराजनं समर्पयामि परशुद्ध्यर्थं आचमनीयं समर्पयामि यजमानश्चार्क्षान् धारयामि लक्ष्मीरमण गोविन्द।